शिवमन्त्रराजैस्तवः अस्य श्रीमन्त्रराजैस्तवस्य ब्रह्माऋषिः अनुष्टुप्छन्दः श्री आत्मनायको देवता। ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं श्री आत्मनाथप्रसादार्थे जपे विनियोगः। ह्रां अंगुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, ह्रूं मध्यमाभ्यां वसट्, ह्रैं अनामिकाभ्यां हुं, ह्रौं कनिष्ठिकाभ्यां वौषट्, ह्रः करतलकरपृष्ठाभ्यां फट्। ध्यानं तुर्यातीतपतोर्ध्वगं गुणपरं सत्तामयं सर्वगं संवेद्यं श्रुतिशीर्षकैरनुपमं सर्वाधिकं शाश्वतम्। ओङ्कारान्तरबिन्दुमध्यसदनं ह्रीङ्कारलभ्यं नुमो। व्योमाकारशिखाविभाविमुनिसन्दृश्यं चिदात्मेश्वरं लम् इत्यादि पञ्चपूजा। ओङ्कारगम्य ओङ्कारवाच्य ओङ्कारविग्रहः ओङ्कारसुक्तिकाममुक्तामणिरोङ्कारवल्लभः ओङ्कारबिलपञ्चास्य ओङ्कारसुशिरोरगः ओङ्कारपञ्जरशुक ओङ्कारान्तरवासकः ओङ्कारनलिनीहंस ओङ्कारावालकन्दरः ओङ्कारसुमसौरभ्य ओङ्कारसमिहव्यवाट् ओङ्कारगोक्षीरसर्पिरोङ्काराम्बरभास्करः ओङ्कारदीपसुज्योतिरोङ्कारद्विजराट्सुधा ओङ्कारवेदोपनिषदो ओङ्कारफलसदृशः ओङ्कारनवमाणिक्यसौधसन्निष्ठभूपतिः नगेन्द्रतनयानाथो नानारूपसमन्वितः नवनीलघनश्यामकन्धरो नागकुण्डलः नमज्जनामरतरुर्नटनोत्सुकमानसः नागभुग्वाहजनको नक्षत्रेशशिखामणिः नवकर्पूरगौराङ्गो नलिनेक्षणसायकः नादबिन्दुकलातीतो नागचरमोत्तरीयकः नागास्य जनको नम्यो नन्दिकेशसमर्चितः नारायणार्चितो नानानिगमोदितमूर्तिमान् नारसिंहमहादर्पकदलीवनकुञ्जरः नमन्नवनमल्लोकसङ्घकारुण्यवार्षिकः नमद्ब्रह्मादिकोटिरनवरत्नोज्ज्वलाङ्घ्रिकः मायातीतो महामायी मनोवाचामगोचरः मञ्जुलाङ्गो महायोगी महामेरुसरासनः मन्मथध्वंसको मौनी मधुधारातिभासकः महीरथो महादेवो महोक्षवरवाहनः माधुर्यजाह्नवीवीचे सम्पुलावितजटातटः मनोरथफलातीतवरप्रदपदाम्बुजः महाप्रलयसञ्चारी महाकालो महानटः मधुरापुरमध्यस्थविमानान्तरवासकः मार्ताण्डकोटिसदृशो मायापुरनिवासकः शिवाकृतिः शिवाकारः शिवानन्दवपुर्धरः शिवाप्रियः शिवाज्ञेयः शिवयोगवनेश्वरः शिवाधारः शिवमयः शिवाशक्तहृदम्बुजः शिवाङ्गीकृतवामाङ्गः शिवलोकेश्वरः शिवः शिवासहायः शिखिदृक्शिखण्डी शिवलोकदः शिवक्षेत्रविलासी च शिखरीन्द्रनिकेतनः शिवभक्तहृदम्भोजी निवासी शिवपूहपतिः वाग्मीवरिष्ठो वरदो वातासविलसत्करः वसुप्रदो वासुदेववर्यचक्रायुधप्रदः वरकुन्दद्रुमावासी वटमूलतटाश्रयः वसुन्धरामराकारो वन्द्यो वात्सल्यवारिधिः वामदेवो वर्यवर्यो वराभयकराम्बुजः वसुरेतावरेण्यश्च वासवाद्यमरार्चितः वशीकृताखिलाण्डश्च वाक्प्रदो वरदेशिकः
यज्ञकृद्यज्ञहृद्यज्ञध्वंसी यज्ञेश्वरो यमी यमाद्यष्टाङ्गसन्दृश्यो यन्ता यज्ञविदुत्तमः यथेच्छासृष्टभुवनो यथार्थजनवत्सलः यताश्रितजनक्लेशो यज्ञसन्दृश्यविग्रहः यमप्रहर्ता यक्षे स सखा यातु गुणान्तकः यज्ञमृग्यो यज्ञसाध्यो यज्ञविश्रान्तिभूरुहः यतीशो यतिचित्तारविन्दानृत्यविधायकः आत्मान्तरात्मा परमात्मादिकैलासनायकः आत्मनाथस्तीर्थनाथः शब्दनाथः सदाशिवः अष्टविंशोत्तरशतैरेतैर्नामाभिरुज्ज्वलम् अखण्डं मन्त्रराजाख्यस्तवमब्जभवोदितं सकृत्पठित्वा मनुजः श्रुत्वा वा सर्वभोगभुक् सर्वाघौघविनिर्मुक्तः सजीवेच्छरदः शतं श्रीमन्त्रराजस्तवस्य ब्रह्माऋषिः अनुष्टुप्छन्दः श्री आत्मनायको देवता ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं श्री आत्मनाथप्रसादार्थे जपे विनियोगः ह्रां अंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां वसट् ह्रैं अनामिकाभ्यां हुं ह्रौं कनिष्ठिकाभ्यां वौसट् ह्रः करतलकरपृष्ठाभ्यां फट् ध्यानं तुर्यातीतपतोर्ध्वगं गुणपरं सत्तामयं सर्वगं संवेद्यं श्रुतिशीर्षकैरनुपमं सर्वाधिकं शाश्वतम् ओङ्कारान्तरबिन्दुमध्यसदनं ह्रीङ्कारलभ्यं नुमो व्योमाकारशिखाविभाविमुनिसन्दृश्यं चिदात्मेश्वरं लम् इत्यादि पञ्चपूजा ओङ्कारगम्य ओङ्कारवाच्य ओङ्कारविग्रहः ओङ्कारसुक्तिकाममुक्तामणिरोङ्कारवल्लभः ओङ्कारबिलपञ्चास्य ओङ्कारसुशिरोरगः ओङ्कारपञ्जरशुक ओङ्कारान्तरवासकः ओङ्कारनलिनीहंस ओङ्कारावालकन्दरः ओङ्कारसुमसौरभ्य ओङ्कारसमिहव्यवाट् ओङ्कारगोक्षीरसर्पिरोङ्काराम्बरभास्करः ओङ्कारदीपसुज्योतिरोङ्कारद्विजराट्सुधा ओङ्कारवेदोपनिषदो ओङ्कारफलसदृशः ओङ्कारनवमाणिक्यसौधसन्निष्ठभूपतिः नगेन्द्रतनयानाथो नानारूपसमन्वितः नवनीलघनश्यामकन्धरो नागकुण्डलः नमज्जनामरतरुर्नटनोत्सुकमानसः नागभुग्वाहजनको नक्षत्रे सशिखामणिः नवकर्पूरगौराङ्गो नलिनेक्षणसायकः नादबिन्दुकलातीतो नागचरमोत्तरीयकः नागास्य जनको नम्यो नन्दिकेशसमर्चितः नारायणार्चितो नानानिगमोदितमूर्तिमान् नारसिंहमहादर्पकदलीवनकुञ्जरः नमन्नवनमल्लोकसङ्घकारुण्यवार्षिकः नमद्ब्रह्मादिकोटिरनवरत्नोज्ज्वलाङ्घ्रिकः मायातीतो महामायी मनोवाचामगोचरः मञ्जुलाङ्गो महायोगी महामेरुसरासनः मन्मथध्वंसको मौनी मधुधारातिभासकः महीरथो महादेवो महोक्षवरवाहनः माधुर्यजाह्नवीवीचे सम्पुलावितजटातटः मनोरथफलातीतवरप्रदपदाम्बुजः महाप्रलयसञ्चारी महाकालो महानटः मधुरापुरमध्यस्थविमानान्तरवासकः मार्ताण्डकोटिसदृशो मायापुरनिवासकः शिवाकृतिः शिवाकारः शिवानन्दववपुर्धरः
शिवाप्रियः शिवाज्ञेयः शिवयोगवनेश्वरः शिवाधारः शिवमयः शिवाशक्तहृदम्बुजः शिवाङ्गीकृतवामाङ्गः शिवलोकेश्वरः शिवः शिवासहायः शिखिदृक्शिखण्डी शिवलोकदः शिवक्षेत्रविलासी च शिखरीन्द्रनिकेतनः शिवभक्तहृदम्भोजी निवासी शिवपूहपतिः वाग्मी वरिष्ठो वरदो वातासविलसत्करः वसुप्रदो वासुदेववर्यचक्रायुधप्रदः वरकुन्दद्रुमावासी वटमूलतटाश्रयः वसुन्धरामराकारो वन्द्यो वात्सल्यवारिधिः वामदेवो वर्यवर्यो वराभयकराम्बुजः वसुरेतावरेण्यश्च वासवाद्यमरार्चितः वशीकृताखिलाण्डश्च वाक्प्रदो वरदेशिकः यज्ञकृद्यज्ञहृद्यज्ञध्वंसी यज्ञेश्वरो यमी यमाद्यष्टाङ्गसन्दृश्यो यन्ता यज्ञविदुत्तमः यथेच्छासृष्टभुवनो यथार्थजनवत्सलः यताश्रितजनक्लेशो यज्ञसन्दृश्य विग्रहः यमप्रहर्ता यक्षेश सखा यातु गुणान्तकः यज्ञमृग्यो यज्ञसाध्यो यज्ञविश्रान्तिभूरुहः यतीशो यतिचित्तारविन्दानृत्यविधायकः आत्मान्तरात्मा परमात्मादिकैलासनायकः आत्मनाथस्तीर्थनाथः शब्दनाथः सदाशिवः अष्टविंशोत्तरशतैरेतैर्नामाभिरुज्ज्वलम् अखण्डं मन्त्रराजाख्यस्तवमब्जभवोदितं सकृत्पठित्वा मनुजः श्रुत्वा वा सर्वभोगभुक् सर्वाघौघविनिर्मुक्तः सजीवेच्छरदः शतं श्रीमन्त्रराजस्तवस्य ब्रह्माऋषिः अनुष्टुप्छन्दः श्री आत्मनायको देवता ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं श्री आत्मनाथप्रसादार्थे जपे विनियोगः ह्रां अंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां वषट् ह्रैं अनामिकाभ्यां हुं ह्रौं कनिष्ठिकाभ्यां वौषट् ह्रः करतलकरपृष्ठाभ्यां फट् ध्यानं तुर्यातीतपतोर्ध्वगं गुणपरं सत्तामयं सर्वगं संवेद्यं श्रुतिशीर्षकैरनुपमं सर्वाधिकं शाश्वतम् ओङ्कारान्तरबिन्दुमध्यसदनं ह्रीङ्कारलभ्यं नुमो व्योमाकारशिखाविभाविमुनिसन्दृश्यं चिदात्मेश्वरं लम् इत्यादि पञ्चपूजा ओङ्कारगम्य ओङ्कारवाच्य ओङ्कारविग्रहः ओङ्कारसुक्तिकाममुक्तामणिरोङ्कारवल्लभः ओङ्कारबिलपञ्चास्य ओङ्कारसुशिरोरगः ओङ्कारपञ्जरशुक ओङ्कारान्तरवासकः ओङ्कारनलिनीहंस ओङ्कारावालकन्दरः ओङ्कारसुमसौरभ्य ओङ्कारसमिहव्यवाट् ओङ्कारगोक्षीरसर्पिरोङ्काराम्बरभास्करः ओङ्कारदीपसुज्योतिरोङ्कारद्विजराट्सुधा ओङ्कारवेदोपनिषदो ओङ्कारफलसदृशः ओङ्कारनवमाणिक्यसौधसन्निष्ठभूपतिः नगेन्द्रतनयानाथो नानारूपसमन्वितः नवनीलघनश्यामकन्धरो नागकुण्डलः नमज्जनामरतरुर्नटनोत्सुकमानसः नागभुग्वाहजनको नक्षत्रेशशिखामणिः नवकर्पूरगौराङ्गो नलिनेक्षणसायकः नादबिन्दुकलातीतो नागचरमोत्तरीयकः नागास्य जनको नम्यो नन्दिकेशसमर्चितः नारायणार्चितो नानानिगमोदितमूर्तिमान्
नारसिंहमहादर्पकदलीवनकुञ्जरः नमन्नवनमल्लोकसङ्घकारुण्यवार्षिकः नमद्ब्रह्मादिकोटिरनवरत्नोज्ज्वलाङ्घ्रिकः मायातीतो महामायी मनोवाचामगोचरः मञ्जुलाङ्गो महायोगी महामेरुसरासनः मन्मथध्वंसको मौनी मधुधारातिभासकः महीरथो महादेवो महोक्षवरवाहनः माधुर्यजाह्नवीवीचे सम्पुलावितजटातटः मनोरथफलातीतवरप्रदपदाम्बुजः महाप्रलयसञ्चारी महाकालो महानटः मधुरापुरमध्यस्थविमानान्तरवासकः मार्ताण्डकोटिसदृशो मायापुरनिवासकः शिवाकृतिः शिवाकारः शिवानन्दवपुर्धरः शिवाप्रियः शिवाज्ञेयः शिवयोगवनेश्वरः शिवाधारः शिवमयः शिवाशक्तहृदम्बुजः शिवाङ्गीकृतवामाङ्गः शिवलोकेश्वरः शिवः शिवासहायः शिखिदृक्शिखण्डी शिवलोकदः शिवक्षेत्रविलासी च शिखरीन्द्रनिकेतनः शिवभक्तहृदम्भोजी निवासी शिवपूहपतिः वाग्मीवरिष्ठो वरदो वातासविलसत्करः वसुप्रदो वासुदेववर्यचक्रायुधप्रदः वरकुन्दद्रुमावासी वटमूलतटाश्रयः वसुन्धरामराकारो वन्द्यो वात्सल्यवारिधिः वामदेवो वर्यवर्यो वराभयकराम्बुजः वसुरेतावरेण्यश्च वासवाद्यमरार्चितः वशीकृताखिलाण्डश्च वाक्प्रदो वरदेशिकः यज्ञकृद्यज्ञहृद्यज्ञध्वंसी यज्ञेश्वरो यमी यमाद्यष्टाङ्गसन्दृश्यो यन्ता यज्ञविदुत्तमः यथेच्छासृष्टभुवनो यथार्थजनवत्सलः यताश्रितजनक्लेशो यज्ञसन्दृश्यविग्रहः यमप्रहर्ता यक्षेश सखा यातु गुणान्तकः यज्ञमृग्यो यज्ञसाध्यो यज्ञविश्रान्तिभूरुहः यतीशो यतिचित्तारविन्दानृत्यविधायकः आत्मान्तरात्मा परमात्मादिकैलासनायकः आत्मनाथस्तीर्थनाथः शब्दनाथः सदाशिवः अष्टविंशोत्तरशतैरेतैर्नामाभिरुज्ज्वलम् अखण्डं मन्त्रराजाख्यस्तवमब्जभवोदितं सकृत्पठित्वा मनुजः श्रुत्वा वा सर्वभोगभुक् सर्वाघौघविनिर्मुक्तः सजीवेच्छरदः शतं श्रीमन्त्रराजस्तवस्य ब्रह्माऋषिः अनुष्टुप्छन्दः श्री आत्मनायको देवता ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं श्री आत्मनाथप्रसादार्थे जपे विनियोगः ह्रां अंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां वषट् ह्रैं अनामिकाभ्यां हुं ह्रौं कनिष्ठिकाभ्यां वौषट् ह्रः करतलकरपृष्ठाभ्यां फट् ध्यानं तुर्यातीतपतोर्ध्वगं गुणपरं सत्तामयं सर्वगं संवेद्यं श्रुतिशीर्षकैरनुपमं सर्वाधिकं शाश्वतम् ओङ्कारान्तरबिन्दुमध्यसदनं ह्रीङ्कारलभ्यं नुमो व्योमाकारशिखाविभाविमुनिसन्दृश्यं चिदात्मेश्वरं लम् इत्यादि पञ्चपूजा ओङ्कारगम्य ओङ्कारवाच्य ओङ्कारविग्रहः ओङ्कारसुक्तिकाममुक्तामणिरोङ्कारवल्लभः ओङ्कारबिलपञ्चास्य ओङ्कारसुशिरोरगः ओङ्कारपञ्जरशुक ओङ्कारान्तरवासकः ओङ्कारनलिनीहंस ओङ्कारावालकन्दरः ओङ्कारसुमसौरभ्य ओङ्कारसमिहव्यवाट्
ओङ्कारगोक्षीरसर्पिरोङ्काराम्बरभास्करः ओङ्कारदीपसुज्योतिरोङ्कारद्विजराट्सुधा ओङ्कारवेदोपनिषदो ओङ्कारफलसदृशः ओङ्कारनवमाणिक्यसौधसन्निष्ठभूपतिः नगेन्द्रतनयानाथो नानारूपसमन्वितः नवनीलघनश्यामकन्धरो नागकुण्डलः नमज्जनामरतरुर्नटनोत्सुकमानसः नागभुग्वाहजनको नक्षत्रे सशिखामणिः नवकर्पूरगौराङ्गो नलिनेक्षणसायकः नादबिन्दुकलातीतो नागचरमोत्तरीयकः नागास्यजनको नम्यो नन्दिकेशसमर्चितः नारायणार्चितो नानानिगमोदितमूर्तिमान् नारसिंहमहादर्पकदलीवनकुञ्जरः नमन्नवनमल्लोकसङ्घकारुण्यवार्षिकः नमद्ब्रह्मादिकोटिरनवरत्नोज्ज्वलाङ्घ्रिकः मायातीतो महामायी मनोवाचामगोचरः मञ्जुलाङ्गो महायोगी महामेरुसरासनः मन्मथध्वंसको मौनी मधुधारातिभासकः महीरथो महादेवो महोक्षवरवाहनः माधुर्यजाह्नवीवीचे सम्पुलावितजटातटः मनोरथफलातीतवरप्रदपदाम्बुजः महाप्रलयसञ्चारी महाकालो महानटः मधुरापुरमध्यस्थविमानान्तरवासकः मार्ताण्डकोटिसदृशो मायापुरनिवासकः शिवाकृतिः शिवाकारः शिवानन्दववपुर्धरः शिवाप्रियः शिवाज्ञेयः शिवयोगवनेश्वरः शिवाधारः शिवमयः शिवाशक्तहृदम्बुजः शिवाङ्गीकृतवामाङ्गः शिवलोकेश्वरः शिवः शिवासहायः शिखिदृक्शिखण्डी शिवलोकदः शिवक्षेत्रविलासी च शिखरीन्द्रनिकेतनः शिवभक्तहृदम्भोजी निवासी शिवपूहपतिः वाग्मीवरिष्ठो वरदो वातासविलसत्करः वसुप्रदो वासुदेववर्यचक्रायुधप्रदः वरकुन्दद्रुमावासी वटमूलतटाश्रयः वसुन्धरामराकारो वन्द्यो वात्सल्यवारिधिः वामदेवो वर्यवर्यो वराभयकराम्बुजः वसुरेतावरेण्यश्च वासवाद्यमरार्चितः वशीकृताखिलाण्डश्च वाक्प्रदो वरदेशिकः यज्ञकृद्यज्ञहृद्यज्ञध्वंसी यज्ञेश्वरो यमी यमाद्यष्टाङ्गसन्दृश्यो यन्ता यज्ञविदुत्तमः यथेच्छासृष्टभुवनो यथार्थजनवत्सलः यथाश्रितजनक्लेशो यज्ञसन्दृश्य विग्रहः यमप्रहर्ता यक्षेश सखा यातु गुणान्तकः यज्ञमृग्यो यज्ञसाध्यो यज्ञविश्रान्तिभूरुहः यतीशो यतिचित्तारविन्दानृत्यविधायकः आत्मान्तरात्मा परमात्मादिकैलासनायकः आत्मनाथस्तीर्थनाथः शब्दनाथः सदाशिवः अष्टविंशोत्तरशतैरेतैर्नामाभिरुज्ज्वलम् अखण्डं मन्त्रराजाख्यस्तवमब्जभवोदितं सकृत्पठित्वा मनुजः श्रुत्वा वा सर्वभोगभुक् सर्वाघौघविनिर्मुक्तः सजीवेच्छरदः शतं श्रीमन्त्रराजस्तवस्य ब्रह्माऋषिः अनुष्टुप्छन्दः श्री आत्मनायको देवता ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं श्री आत्मनाथप्रसादार्थे जपे विनियोगः ह्रां अंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां वषट् ह्रैं अनामिकाभ्यां हुं ह्रौं कनिष्ठिकाभ्यां वौषट् ह्रः करतलकरपृष्ठाभ्यां फट् ध्यानं
तुर्यातीतपतोर्ध्वगं गुणपरं सत्तामयं सर्वगं संवेद्यं श्रुतिशीर्षकैरनुपमं सर्वाधिकं शाश्वतम् ओङ्कारान्तरबिन्दुमध्यसदनं ह्रीङ्कारलभ्यं नुमो व्योमाकारशिखाविभाविमुनिसन्दृश्यं चिदात्मेश्वरं लम् इत्यादि पञ्चपूजा ओङ्कारगम्य ओङ्कारवाच्य ओङ्कारविग्रहः ओङ्कारसुक्तिकाममुक्तामणिरोङ्कारवल्लभः ओङ्कारबिलपञ्चास्य ओङ्कारसुशिरोरगः ओङ्कारपञ्जरशुक ओङ्कारान्तरवासकः ओङ्कारनलिनीहंस ओङ्कारावालकन्दरः ओङ्कारसुमसौरभ्य ओङ्कारसमिहव्यवाट् ओङ्कारगोक्षीरसर्पिरोङ्काराम्बरभास्करः ओङ्कारदीपसुज्योतिरोङ्कारद्विजराट्सुधा ओङ्कारवेदोपनिषदो ओङ्कारफलसदृशः ओङ्कारनवमाणिक्यसौधसन्निष्ठभूपतिः नगेन्द्रतनयानाथो नानारूपसमन्वितः नवनीलघनश्यामकन्धरो नागकुण्डलः नमज्जनामरतरुर्नटनोत्सुकमानसः नागभुग्वाहजनको नक्षत्रेशशिखामणिः नवकर्पूरगौराङ्गो नलिनेक्षणसायकः नादबिन्दुकलातीतो नागचरमोत्तरीयकः नागास्य जनको नम्यो नन्दिकेशसमर्चितः नारायणार्चितो नानानिगमोदितमूर्तिमान् नारसिंहमहादर्पकदलीवनकुञ्जरः नमन्नवनमल्लोकसङ्घकारुण्यवार्षिकः नमद्ब्रह्मादिकोटिरनवरत्नोज्ज्वलाङ्घ्रिकः मायातीतो महामायी मनोवाचामगोचरः मञ्जुलाङ्गो महायोगी महामेरुसरासनः मन्मथध्वंसको मौनी मधुधारातिभासकः महीरथो महादेवो महोक्षवरवाहनः माधुर्यजाह्नवीवीचे सम्पुलावितजटातटः मनोरथफलातीतवरप्रदपदाम्बुजः महाप्रलयसञ्चारी महाकालो महानटः मधुरापुरमध्यस्थविमानान्तरवासकः मार्ताण्डकोटिसदृशो मायापुरनिवासकः शिवाकृतिः शिवाकारः शिवानन्दवपुर्धरः शिवाप्रियः शिवाज्ञेयः शिवयोगवनेश्वरः शिवाधारः शिवमयः शिवाशक्तहृदम्बुजः शिवाङ्गीकृतवामाङ्गः शिवलोकेश्वरः शिवः शिवासहायः शिखिदृक्शिखण्डी शिवलोकदः शिवक्षेत्रविलासी च शिखरीन्द्रनिकेतनः शिवभक्तहृदम्भोजी निवासी शिवपूहपतिः वाग्मीवरिष्ठो वरदो वातासविलसत्करः वसुप्रदो वासुदेववर्यचक्रायुधप्रदः वरकुन्दद्रुमावासी वटमूलतटाश्रयः वसुन्धरामराकारो वन्द्यो वात्सल्यवारिधिः वामदेवो वर्यवर्यो वराभयकराम्बुजः वसुरेतावरेण्यश्च वासवाद्यमरार्चितः वशीकृताखिलाण्डश्च वाक्प्रदो वरदेशिकः यज्ञकृद्यज्ञहृद्यज्ञध्वंसी यज्ञेश्वरो यमी यमाद्यष्टाङ्गसन्दृश्यो यन्ता यज्ञविदुत्तमः यथेच्छासृष्टभुवनो यथार्थजनवत्सलः यताश्रितजनक्लेशो यज्ञसन्दृश्यविग्रहः यमप्रहर्ता यक्षेश सखा यातु गुणान्तकः यज्ञमृग्यो यज्ञसाध्यो यज्ञविश्रान्तिभूरुहः यतीशो यतिचित्तारविन्दानृत्यविधायकः आत्मान्तरात्मा परमात्मादिकैलासनायकः
आत्मनाथस्तीर्थनाथः शब्दनाथः सदाशिवः अष्टविंशोत्तरशतैरेतैर्नामाभिरुज्ज्वलम् अखण्डं मन्त्रराजाख्यस्तवमब्जभवोदितं सकृत्पठित्वा मनुजः श्रुत्वा वा सर्वभोगभुक् सर्वाघौघविनिर्मुक्तः सजीवेच्छरदः शतं श्रीमन्त्रराजस्तवस्य ब्रह्माऋषिः अनुष्टुप् छन्दः श्री आत्मनायको देवता ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं श्री आत्मनाथप्रसादार्थे जपे विनियोगः ह्रां अंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां वषट् ह्रैं अनामिकाभ्यां हुं ह्रौं कनिष्ठिकाभ्यां वौषट् ह्रः करतलकरपृष्ठाभ्यां फट् ध्यानं तुर्यातीतपतोर्ध्वगं गुणपरं सत्तामयं सर्वगं संवेद्यं श्रुतिशीर्षकैरनुपमं सर्वाधिकं शाश्वतम् ओङ्कारान्तरबिन्दुमध्यसदनं ह्रीङ्कारलभ्यं नुमो व्योमाकारशिखाविभाविमुनिसन्दृश्यं चिदात्मेश्वरं लम् इत्यादि पञ्चपूजा ओङ्कारगम्य ओङ्कारवाच्य ओङ्कारविग्रहः ओङ्कारसुक्तिकाममुक्तामणिरोङ्कारवल्लभः ओङ्कारबिलपञ्चास्य ओङ्कारसुशिरोरगः ओङ्कारपञ्जरशुक ओङ्कारान्तरवासकः ओङ्कारनलिनीहंस ओङ्कारावालकन्दरः ओङ्कारसुमसौरभ्य ओङ्कारसमिहव्यवाट् ओङ्कारगोक्षीरसर्पिरोङ्काराम्बरभास्करः ओङ्कारदीपसुज्योतिरोङ्कारद्विजराट्सुधा ओङ्कारवेदोपनिषदो ओङ्कारफलसदृशः ओङ्कारनवमाणिक्यसौधसन्निष्ठभूपतिः नगेन्द्रतनयानाथो नानारूपसमन्वितः नवनीलघनश्यामकन्धरो नागकुण्डलः नमज्जनामरतरुर्नटनोत्सुकमानसः नागभुग्वाहजनको नक्षत्रे सशिखामणिः नवकर्पूरगौराङ्गो नलिनेक्षणसायकः नादबिन्दुकलातीतो नागचरमोत्तरीयकः नागास्य जनको नम्यो नन्दिकेशसमर्चितः नारायणार्चितो नानानिगमोदितमूर्तिमान् नारसिंहमहादर्पकदलीवनकुञ्जरः नमन्नवनमल्लोकसङ्घकारुण्यवार्षिकः नमद्ब्रह्मादिकोटिरनवरत्नोज्ज्वलाङ्घ्रिकः मायातीतो महामायी मनोवाचामगोचरः मञ्जुलाङ्गो महायोगी महामेरुसरासनः मन्मथध्वंसको मौनी मधुधारातिभासकः महीरथो महादेवो महोक्षवरवाहनः माधुर्यजाह्नवीवीचे सम्पुलावितजटातटः मनोरथफलातीतवरप्रदपदाम्बुजः महाप्रलयसञ्चारी महाकालो महानटः मधुरापुरमध्यस्थविमानान्तरवासकः मार्ताण्डकोटिसदृशो मायापुरनिवासकः शिवाकृतिः शिवाकारः शिवानन्दववपुर्धरः शिवाप्रियः शिवाज्ञेयः शिवयोगवनेश्वरः शिवाधारः शिवमयः शिवाशक्तहृदम्बुजः शिवाङ्गीकृतवामाङ्गः शिवलोकेश्वरः शिवः शिवासहायः शिखिदृक्शिखण्डी शिवलोकदः शिवक्षेत्रविलासी च शिखरीन्द्रनिकेतनः शिवभक्तहृदम्भोजी निवासी शिवपूहपतिः वाग्मीवरिष्ठो वरदो वातासविलसत्करः वसुप्रदो वासुदेववर्यचक्रायुधप्रदः वरकुन्दद्रुमावासी वटमूलतटाश्रयः
वसुन्धरामराकारो वन्द्यो वात्सल्यवारिधिः वामदेवो वर्यवर्यो वराभयकराम्बुजः वसुरेतावरेण्यश्च वासवाद्यमरार्चितः वशीकृताखिलाण्डश्च वाक्प्रदो वरदेशिकः यज्ञकृद्यज्ञहृद्यज्ञध्वंसी यज्ञेश्वरो यमी यमाद्यष्टाङ्गसन्दृश्यो यन्ता यज्ञविदुत्तमः यथेच्छासृष्टभुवनो यथार्थजनवत्सलः यथाश्रितजनक्लेशो यज्ञसन्दृश्य विग्रहः यमप्रहर्ता यक्षेश सखा यातु गुणान्तकः यज्ञमृग्यो यज्ञसाध्यो यज्ञविश्रान्तिभूरुहः यतीशो यतिचित्तारविन्दानृत्यविधायकः आत्मान्तरात्मा परमात्मादिकैलासनायकः आत्मनाथस्तीर्थनाथः शब्दनाथः सदाशिवः अष्टविंशोत्तरशतैरेतैर्नामाभिरुज्ज्वलम् अखण्डं मन्त्रराजाख्यस्तवमब्जभवोदितं सकृत्पठित्वा मनुजः श्रुत्वा वा सर्वभोगभुक् सर्वाघौघविनिर्मुक्तः सजीवेच्छरदः शतं श्रीमन्त्रराजस्तवस्य ब्रह्माऋषिः अनुष्टुप्छन्दः श्री आत्मनायको देवता ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं श्री आत्मनाथप्रसादार्थे जपे विनियोगः ह्रां अंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां वसट् ह्रैं अनामिकाभ्यां हुं ह्रौं कनिष्ठिकाभ्यां वौसट् ह्रः करतलकरपृष्ठाभ्यां फट् ध्यानं तुर्यातीतपतोर्ध्वगं गुणपरं सत्तामयं सर्वगं संवेद्यं श्रुतिशीर्षकैरनुपमं सर्वाधिकं शाश्वतम् ओङ्कारान्तरबिन्दुमध्यसदनं ह्रीङ्कारलभ्यं नुमो व्योमाकारशिखाविभाविमुनिसन्दृश्यं चिदात्मेश्वरं लम् इत्यादि पञ्चपूजा ओङ्कारगम्य ओङ्कारवाच्य ओङ्कारविग्रहः ओङ्कारसुक्तिकाममुक्तामणिरोङ्कारवल्लभः ओङ्कारबिलपञ्चास्य ओङ्कारसुशिरोरगः ओङ्कारपञ्जरशुक ओङ्कारान्तरवासकः ओङ्कारनलिनीहंस ओङ्कारावालकन्दरः ओङ्कारसुमसौरभ्य ओङ्कारसमिहव्यवाट् ओङ्कारगोक्षीरसर्पिरोङ्काराम्बरभास्करः ओङ्कारदीपसुज्योतिरोङ्कारद्विजराट्सुधा ओङ्कारवेदोपनिषदो ओङ्कारफलसदृशः ओङ्कारनवमाणिक्यसौधसन्निष्ठभूपतिः नगेन्द्रतनयानाथो नानारूपसमन्वितः नवनीलघनश्यामकन्धरो नागकुण्डलः नमज्जनामरतरुर्नटनोत्सुकमानसः नागभुग्वाहजनको नक्षत्रेशशिखामणिः नवकर्पूरगौराङ्गो नलिनेक्षणसायकः नादबिन्दुकलातीतो नागचरमोत्तरीयकः नागास्य जनको नम्यो नन्दिकेशसमर्चितः नारायणार्चितो नानानिगमोदितमूर्तिमान् नारसिंहमहादर्पकदलीवनकुञ्जरः नमन्नवनमल्लोकसङ्घकारुण्यवार्षिकः नमद्ब्रह्मादिकोटिरनवरत्नोज्ज्वलाङ्घ्रिकः मायातीतो महामायी मनोवाचामगोचरः मञ्जुलाङ्गो महायोगी महामेरुसरासनः मन्मथध्वंसको मौनी मधुधारातिभासकः महीरथो महादेवो महोक्षवरवाहनः माधुर्यजाह्नवीवीचे सम्पुलावितजटातटः मनोरथफलातीतवरप्रदपदाम्बुजः
महाप्रलयसञ्चारी महाकालो महानटः मधुरापुरमध्यस्थ विमानान्तरवासकः मार्ताण्डकोटिसदृशो मायापुरनिवासकः शिवाकृतिः शिवाकारः शिवानन्दवपुर्धरः शिवाप्रियः शिवाज्ञेयः शिवयोगवनेश्वरः शिवाधारः शिवमयः शिवाशक्तहृदम्बुजः शिवाङ्गीकृतवामाङ्गः शिवलोकेश्वरः शिवः शिवासहायः शिखिदृक्शिखण्डी शिवलोकदः शिवक्षेत्रविलासी च शिखरीन्द्रनिकेतनः शिवभक्तहृदम्भोजी निवासी शिवपूहपतिः वाग्मी वरिष्ठो वरदो वातासविलसत्करः वसुप्रदो वासुदेववर्यचक्रायुधप्रदः वरकुन्दद्रुमावासी वटमूलतटाश्रयः वसुन्धरामराकारो वन्द्यो वात्सल्यवारिधिः वामदेवो वर्यवर्यो वराभयकराम्बुजः वसुरेतावरेण्यश्च वासवाद्यमरार्चितः वशीकृताखिलाण्डश्च वाक्प्रदो वरदेशिकः यज्ञकृद्यज्ञहृद्यज्ञध्वंसी यज्ञेश्वरो यमी यमाद्यष्टाङ्गसन्दृश्यो यन्ता यज्ञविदुत्तमः यथेच्छासृष्टभुवनो यथार्थजनवत्सलः यताश्रितजनक्लेशो यज्ञसन्दृश्यविग्रहः यमप्रहर्ता यक्षेश सखा यातु गुणान्तकः यज्ञमृग्यो यज्ञसाध्यो यज्ञविश्रान्तिभूरुहः यतीशो यतिचित्तारविन्दानृत्यविधायकः आत्मान्तरात्मा परमात्मादिकैलासनायकः आत्मनाथस्तीर्थनाथः शब्दनाथः सदाशिवः अष्टविंशोत्तरशतैरेतैर्नामाभिरुज्ज्वलम् अखण्डं मन्त्रराजाख्यस्तवमब्जभवोदितं सकृत्पठित्वा मनुजः श्रुत्वा वा सर्वभोगभुक् सर्वाघौघविनिर्मुक्तः सजीवेच्छरदः शतं श्रीमन्त्रराजस्तवस्य ब्रह्माऋषिः अनुष्टुप्छन्दः श्री आत्मनायको देवता ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं श्री आत्मनाथप्रसादार्थे जपे विनियोगः ह्रां अंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां वषट् ह्रैं अनामिकाभ्यां हुं ह्रौं कनिष्ठिकाभ्यां वौषट् ह्रः करतलकरपृष्ठाभ्यां फट् ध्यानं तुर्यातीतपतोर्ध्वगं गुणपरं सत्तामयं सर्वगं संवेद्यं श्रुतिशीर्षकैरनुपमं सर्वाधिकं शाश्वतम् ओङ्कारान्तरबिन्दुमध्यसदनं ह्रीङ्कारलभ्यं नुमो व्योमाकारशिखाविभाविमुनिसन्दृश्यं चिदात्मेश्वरं लम् इत्यादि पञ्चपूजा ओङ्कारगम्य ओङ्कारवाच्य ओङ्कारविग्रहः ओङ्कारसुक्तिकाममुक्तामणिरोङ्कारवल्लभः ओङ्कारबिलपञ्चास्य ओङ्कारसुशिरोरगः ओङ्कारपञ्जरशुक ओङ्कारान्तरवासकः ओङ्कारनलिनीहंस ओङ्कारावालकन्दरः ओङ्कारसुमसौरभ्य ओङ्कारसमिहव्यवाट् ओङ्कारगोक्षीरसर्पिरोङ्काराम्बरभास्करः ओङ्कारदीपसुज्योतिरोङ्कारद्विजराट्सुधा ओङ्कारवेदोपनिषदो ओङ्कारफलसदृशः ओङ्कारनवमाणिक्यसौधसन्निष्ठभूपतिः नगेन्द्रतनयानाथो नानारूपसमन्वितः नवनीलघनश्यामकन्धरो नागकुण्डलः नमज्जनामरतरुर्नटनोत्सुकमानसः नागभुग्वाहजनको नक्षत्रे सशिखामणिः
नवकर्पूरगौराङ्गो नलिनेक्षणसायकः नादबिन्दुकलातीतो नागचरमोत्तरीयकः नागास्य जनको नम्यो नन्दिकेशसमर्चितः नारायणार्चितो नानानिगमोदितमूर्तिमान् नारसिंहमहादर्पकदलीवनकुञ्जरः नमन्नवनमल्लोकसङ्घकारुण्यवार्षिकः नमद्ब्रह्मादिकोटिरनवरत्नोज्ज्वलाङ्घ्रिकः मायातीतो महामायी मनोवाचामगोचरः मञ्जुलाङ्गो महायोगी महामेरुसरासनः मन्मथध्वंसको मौनी मधुधारातिभासकः महीरथो महादेवो महोक्षवरवाहनः माधुर्यजाह्नवीवीचे सम्पुलावितजटातटः मनोरथफलातीतवरप्रदपदाम्बुजः महाप्रलयसञ्चारी महाकालो महानटः मधुरापुरमध्यस्थविमानान्तरवासकः मार्ताण्डकोटिसदृशो मायापुरनिवासकः शिवाकृतिः शिवाकारः शिवानन्दववपुर्धरः शिवाप्रियः शिवाज्ञेयः शिवयोगवनेश्वरः शिवाधारः शिवमयः शिवाशक्तहृदम्बुजः शिवाङ्गीकृतवामाङ्गः शिवलोकेश्वरः शिवः शिवासहायः शिखिदृक्शिखण्डी शिवलोकदः शिवक्षेत्रविलासी च शिखरीन्द्रनिकेतनः शिवभक्तहृदम्भोजी निवासी शिवपूहपतिः वाग्मीवरिष्ठो वरदो वातासविलसत्करः वसुप्रदो वासुदेववर्यचक्रायुधप्रदः वरकुन्दद्रुमावासी वटमूलतटाश्रयः वसुन्धरामराकारो वन्द्यो वात्सल्यवारिधिः वामदेवो वर्यवर्यो वराभयकराम्बुजः वसुरेतावरेण्यश्च वासवाद्यमरार्चितः वशीकृताखिलाण्डश्च वाक्प्रदो वरदेशिकः यज्ञकृद्यज्ञहृद्यज्ञध्वंसी यज्ञेश्वरो यमी यमाद्यष्टाङ्गसन्दृश्यो यन्ता यज्ञविदुत्तमः यथेच्छासृष्टभुवनो यथार्थजनवत्सलः यथाश्रितजनक्लेशो यज्ञसन्दृश्य विग्रहः यमप्रहर्ता यक्षेश सखा यातु गुणान्तकः यज्ञमृग्यो यज्ञसाध्यो यज्ञविश्रान्तिभूरुहः यतीशो यतिचित्तारविन्दानृत्तविधायकः आत्मान्तरात्मा परमात्मादिकैलासनायकः आत्मनाथस्तीर्थनाथः शब्दनाथः सदाशिवः अष्टविंशोत्तरशतैरेतैर्नामाभिरुज्ज्वलम् अखण्डं मन्त्रराजाख्यस्तवमब्जभवोदितं सकृत्पठित्वा मनुजः श्रुत्वा वा सर्वभोगभुक् सर्वाघौघविनिर्मुक्तः सजीवेच्छरदः शतं श्रीमन्त्रराजस्तवस्य ब्रह्माऋषिः अनुष्टुप्छन्दः श्री आत्मनायको देवता ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं श्री आत्मनाथप्रसादार्थे जपे विनियोगः ह्रां अंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां वसट् ह्रैं अनामिकाभ्यां हुं ह्रौं कनिष्ठिकाभ्यां वौसट् ह्रः करतलकरपृष्ठाभ्यां फट् ध्यानं तुर्यातीतपतोर्ध्वगं गुणपरं सत्तामयं सर्वगं संवेद्यं श्रुतिशीर्षकैरनुपमं सर्वाधिकं शाश्वतम् ओङ्कारान्तरबिन्दुमध्यसदनं ह्रीङ्कारलभ्यं नुमो व्योमाकारशिखाविभाविमुनिसन्दृश्यं चिदात्मेश्वरं लम् इत्यादि पञ्चपूजा ओङ्कारगम्य ओङ्कारवाच्य ओङ्कारविग्रहः ओङ्कारसुक्तिकाममुक्तामणिरोङ्कारवल्लभः
ओङ्कारबिलपञ्चास्य ओङ्कारसुशिरोरगः ओङ्कारपञ्जरशुक ओङ्कारान्तरवासकः ओङ्कारनलिनीहंस ओङ्कारावालकन्दरः ओङ्कारसुमसौरभ्य ओङ्कारसमिहव्यवाट् ओङ्कारगोक्षीरसर्पिरोङ्काराम्बरभास्करः ओङ्कारदीपसुज्योतिरोङ्कारद्विजराट्सुधा ओङ्कारवेदोपनिषदो ओङ्कारफलसदृशः ओङ्कारनवमाणिक्यसौधसन्निष्ठभूपतिः नगेन्द्रतनयानाथो नानारूपसमन्वितः नवनीलघनश्यामकन्धरो नागकुण्डलः नमज्जनामरतरुर्नटनोत्सुकमानसः नागभुग्वाहजनको नक्षत्रेशशिखामणिः नवकर्पूरगौराङ्गो नलिनेक्षणसायकः नादबिन्दुकलातीतो नागचरमोत्तरीयकः नागास्य जनको नम्यो नन्दिकेशसमर्चितः नारायणार्चितो नानानिगमोदितमूर्तिमान् नारसिंहमहादर्पकदलीवनकुञ्जरः नमन्नवनमल्लोकसङ्घकारुण्यवार्षिकः नमद्ब्रह्मादिकोटिरनवरत्नोज्ज्वलाङ्घ्रिकः मायातीतो महामायी मनोवाचामगोचरः मञ्जुलाङ्गो महायोगी महामेरुसरासनः मन्मथध्वंसको मौनी मधुधारातिभासकः महीरथो महादेवो महोक्षवरवाहनः माधुर्यजाह्नवीवीची सम्पुलावितजटातटः मनोरथफलातीतवरप्रदपदाम्बुजः महाप्रलयसञ्चारी महाकालो महानटः मधुरापुरमध्यस्थविमानान्तरवासकः मार्ताण्डकोटिसदृशो मायापुरनिवासकः शिवाकृतिः शिवाकारः शिवानन्दववपुर्धरः शिवाप्रियः शिवाज्ञेयः शिवयोगवनेश्वरः शिवाधारः शिवमयः शिवाशक्तहृदम्बुजः शिवाङ्गीकृतवामाङ्गः शिवलोकेश्वरः शिवः शिवासहायः शिखिदृक्शिखण्डी शिवलोकदः शिवक्षेत्रविलासी च शिखरीन्द्रनिकेतनः शिवभक्तहृदम्भोजी निवासी शिवपूहपतिः वाग्मीवरिष्ठो वरदो वातासविलसत्करः वसुप्रदो वासुदेववर्यचक्रायुधप्रदः वरकुन्दद्रुमावासी वटमूलतटाश्रयः वसुन्धरामराकारो वन्द्यो वात्सल्यवारिधिः वामदेवो वर्यवर्यो वराभयकराम्बुजः वसुरेतावरेण्यश्च वासवाद्यमरार्चितः वशीकृताखिलाण्डश्च वाक्प्रदो वरदेशिकः यज्ञकृद्यज्ञहृद्यज्ञध्वंसी यज्ञेश्वरो यमी यमाद्यष्टाङ्गसन्दृश्यो यन्ता यज्ञविदुत्तमः यथेच्छासृष्टभुवनो यथार्थजनवत्सलः यताश्रितजनक्लेशो यज्ञसन्दृश्यविग्रहः यमप्रहर्ता यक्षेश सखा यातु गुणान्तकः यज्ञमृग्यो यज्ञसाध्यो यज्ञविश्रान्तिभूरुहः यतीशो यतिचित्तारविन्दानृत्यविधायकः आत्मान्तरात्मा परमात्मादिकैलासनायकः आत्मनाथस्तीर्थनाथः शब्दनाथः सदाशिवः अष्टविंशोत्तरशतैरेतैर्नामभिरुज्ज्वलम् अखण्डं मन्त्रराजाख्यस्तवमब्जभवोदितं सकृत्पठित्वा मनुजः श्रुत्वा वा सर्वभोगभुक् सर्वाघौघविनिर्मुक्तः सजीवेच्छरदः शतं श्रीमन्त्रराजस्तवस्य ब्रह्माऋषिः अनुष्टुप्छन्दः श्री आत्मनायको देवता ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं
श्री आत्मनाथ प्रसादार्थे जपे विनियोगः। ह्रां अंगुष्ठाभ्यां नमः। ह्रीं तर्जनीभ्यां नमः। ह्रूं मध्यमाभ्यां वसट्। ह्रैं अनामिकाभ्यां हुं। ह्रौं कनिष्ठिकाभ्यां वौसट्। ह्रः करतलकरपृष्ठाभ्यां फट्। ध्यानं तुर्यातीतपतोर्ध्वगं गुणपरं सत्तामयं सर्वगं संवेद्यं श्रुतिशीर्षकैरनुपमं सर्वाधिकं शाश्वतम् ओङ्कारान्तरबिन्दुमध्यसदनं ह्रीङ्कारलभ्यं नुमो। व्योमाकारशिखाविभाविमुनिसन्दृश्यं चिदात्मेश्वरं लम् इत्यादि पञ्चपूजा। ओङ्कारगम्य ओङ्कारवाच्य ओङ्कारविग्रहः। ओङ्कारसुक्तिकाममुक्तामणिरोङ्कारवल्लभः। ओङ्कारबिलपञ्चास्य ओङ्कारसुशिरोरगः। ओङ्कारपञ्जरशुक ओङ्कारान्तरवासकः। ओङ्कारनलिनीहंस ओङ्कारावालकन्दरः। ओङ्कारसुमसौरभ्य ओङ्कारसमिहव्यवाट्। ओङ्कारगोक्षीरसर्पिरोङ्काराम्बरभास्करः। ओङ्कारदीपसुज्योतिरोङ्कारद्विजराट्सुधा। ओङ्कारवेदोपनिषदो ओङ्कारफलसदृशः। ओङ्कारनवमाणिक्यसौधसन्निष्ठभूपतिः। नगेन्द्रतनयानाथो नानारूपसमन्वितः। नवनीलघनश्यामकन्धरो नागकुण्डलः। नमज्जनामरतरुर्नटनोत्सुकमानसः। नागभुग्वाहजनको नक्षत्रेशशिखामणिः। नवकर्पूरगौराङ्गो नलिनेक्षणसायकः। नादबिन्दुकलातीतो नागचरमोत्तरीयकः। नागास्य जनको नम्यो नन्दिकेशसमर्चितः। नारायणार्चितो नानानिगमोदितमूर्तिमान्। नारसिंहमहादर्पकदलीवनकुञ्जरः। नमन्नवनमल्लोकसङ्घकारुण्यवार्षिकः। नमद्ब्रह्मादिकोटिरनवरत्नोज्ज्वलाङ्घ्रिकः। मायातीतो महामायी मनोवाचामगोचरः। मञ्जुलाङ्गो महायोगी महामेरुसरासनः। मन्मथध्वंसको मौनी मधुधारातिभासकः। महीरथो महादेवो महोक्षवरवाहनः। माधुर्यजाह्नवीवीचे सम्पुलावितजटातटः। मनोरथफलातीतवरप्रदपदाम्बुजः। महाप्रलयसञ्चारी महाकालो महानटः। मधुरापुरमध्यस्थविमानान्तरवासकः। मार्ताण्डकोटिसदृशो मायापुरनिवासकः। शिवाकृतिः शिवाकारः शिवानन्दवपुर्धरः। शिवाप्रियः शिवाज्ञेयः शिवयोगवनेश्वरः। शिवाधारः शिवमयः शिवाशक्तहृदम्बुजः। शिवाङ्गीकृतवामाङ्गः शिवलोकेश्वरः शिवः। शिवासहायः शिखिदृक्शिखण्डी शिवलोकदः। शिवक्षेत्रविलासी च शिखरीन्द्रनिकेतनः। शिवभक्तहृदम्भोजी निवासी शिवपूहपतिः। वाग्मीवरिष्ठो वरदो वातासविलसत्करः। वसुप्रदो वासुदेववर्यचक्रायुधप्रदः। वरकुन्दद्रुमावासी वटमूलतटाश्रयः। वसुन्धरामराकारो वन्द्यो वात्सल्यवारिधिः। वामदेवो वर्यवर्यो वराभयकराम्बुजः। वसुरेतावरेण्यश्च वासवाद्यमरार्चितः। वशीकृताखिलाण्डश्च वाक्प्रदो वरदेशिकः। यज्ञकृद्यज्ञहृद्यज्ञध्वंसी यज्ञेश्वरो यमी। यमाद्यष्टाङ्गसन्दृश्यो यन्ता यज्ञविदुत्तमः। यथेच्छासृष्टभुवनो यथार्थजनवत्सलः।
यताश्रितजनक्लेशो यज्ञसन्दृश्य विग्रहः यमप्रहर्ता यक्षे स सखा यातु गुणान्तकः यज्ञमृग्यो यज्ञसाध्यो यज्ञविश्रान्तिभूरुहः यतीशो यतिचित्तारविन्दानृत्तविधायकः आत्मान्तरात्मा परमात्मादिकैलासनायकः आत्मनाथस्तीर्थनाथः शब्दनाथः सदाशिवः अष्टविंशोत्तरशतैरेतैर्नामाभिरुज्ज्वलम् अखण्डं मन्त्रराजाख्यस्तवमब्जभवोदितं सकृत्पठित्वा मनुजः श्रुत्वा वा सर्वभोगभुक् सर्वाघौघविनिर्मुक्तः सजीवेच्छरदः शतं श्रीमन्त्रराजस्तवस्य ब्रह्माऋषिः अनुष्टुप्छन्दः श्री आत्मनायको देवता ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं श्री आत्मनाथप्रसादार्थे जपे विनियोगः ह्रां अंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां वसट् ह्रैं अनामिकाभ्यां हुं ह्रौं कनिष्ठिकाभ्यां वौसट् ह्रः करतलकरपृष्ठाभ्यां फट् ध्यानं तुर्यातीतपतोर्ध्वगं गुणपरं सत्तामयं सर्वगं संवेद्यं श्रुतिशीर्षकैरनुपमं सर्वाधिकं शाश्वतम् ओङ्कारान्तरबिन्दुमध्यसदनं ह्रीङ्कारलभ्यं नुमो व्योमाकारशिखाविभाविमुनिसन्दृश्यं चिदात्मेश्वरं लम् इत्यादि पञ्चपूजा ओङ्कारगम्य ओङ्कारवाच्य ओङ्कारविग्रहः ओङ्कारसुक्तिकाममुक्तामणिरोङ्कारवल्लभः ओङ्कारबिलपञ्चास्य ओङ्कारसुशिरोरगः ओङ्कारपञ्जरशुक ओङ्कारान्तरवासकः ओङ्कारनलिनीहंस ओङ्कारावालकन्दरः ओङ्कारसुमसौरभ्य ओङ्कारसमिहव्यवाट् ओङ्कारगोक्षीरसर्पिरोङ्काराम्बरभास्करः ओङ्कारदीपसुज्योतिरोङ्कारद्विजराट्सुधा ओङ्कारवेदोपनिषदो ओङ्कारफलसदृशः ओङ्कारनवमाणिक्यसौधसन्निष्ठभूपतिः नगेन्द्रतनयानाथो नानारूपसमन्वितः नवनीलघनश्यामकन्धरो नागकुण्डलः नमज्जनामरतरुर्नटनोत्सुकमानसः नागभुग्वाहजनको नक्षत्रे सशिखामणिः नवकर्पूरगौराङ्गो नलिनेक्षणसायकः नादबिन्दुकलातीतो नागचरमोत्तरीयकः नागास्य जनको नम्यो नन्दिकेशसमर्चितः नारायणार्चितो नानानिगमोदितमूर्तिमान् नारसिंहमहादर्पकदलीवनकुञ्जरः नमन्नवनमल्लोकसङ्घकारुण्यवार्षिकः नमद्ब्रह्मादिकोटिरनवरत्नोज्ज्वलाङ्घ्रिकः मायातीतो महामायी मनोवाचामगोचरः मञ्जुलाङ्गो महायोगी महामेरुसरासनः मन्मथध्वंसको मौनी मधुधारातिभासकः महीरथो महादेवो महोक्षवरवाहनः माधुर्यजाह्नवीवीचे सम्पुलावितजटातटः मनोरथफलातीतवरप्रदपदाम्बुजः महाप्रलयसञ्चारी महाकालो महानटः मधुरापुरमध्यस्थविमानान्तरवासकः मार्ताण्डकोटिसदृशो मायापुरनिवासकः शिवाकृतिः शिवाकारः शिवानन्दवपुर्धरः शिवाप्रियः शिवाज्ञेयः शिवयोगवनेश्वरः शिवाधारः शिवमयः शिवाशक्तहृदम्बुजः शिवाङ्गीकृतवामाङ्गः शिवलोकेश्वरः शिवः शिवासहायः शिखिदृक् शिखण्डी शिवलोकदः
शिवक्षेत्रविलासी च शिखरेन्द्रनिकेतनः शिवभक्तहृदम्भोजी निवासी शिवपूहपतिः वाग्मी वरिष्ठो वरदो वातासविलसत्करः वसुप्रदो वासुदेववर्यचक्रायुधप्रदः वरकुन्दद्रुमावासी वटमूलतटाश्रयः वसुन्धरामराकारो वन्द्यो वात्सल्यवारिधिः वामदेवो वर्यवर्यो वराभयकराम्बुजः वसुरेतावरेण्यश्च वासवाद्यमरार्चितः वशीकृताखिलाण्डश्च वाक्प्रदो वरदेशिकः यज्ञकृद्यज्ञहृद्यज्ञध्वंसी यज्ञेश्वरो यमी यमाद्यष्टाङ्गसन्दृश्यो यन्ता यज्ञविदुत्तमः यथेच्छासृष्टभुवनो यथार्थजनवत्सलः यथाश्रितजनक्लेशो यज्ञसन्दृश्य विग्रहः यमप्रहर्ता यक्षेश सखा यातु गुणान्तकः यज्ञमृग्यो यज्ञसाध्यो यज्ञविश्रान्तिभूरुहः यतीशो यतिचित्तारविन्दानृत्यविधायकः आत्मान्तरात्मा परमात्मादिकैलासनायकः आत्मनाथस्तीर्थनाथः शब्दनाथः सदाशिवः अष्टविंशोत्तरशतैरेतैर्नामभिरुज्ज्वलम् अखण्डं मन्त्रराजाख्यस्तवमब्जभवोदितं सकृत्पठित्वा मनुजः श्रुत्वा वा सर्वभोगभुक् सर्वाघौघविनिर्मुक्तः सजीवेच्छरदः शतं धौम्येनोपदिष्टः पुरूरवसे कृतः श्रीमंत्रराजस्तवः संपूर्णम। प्रिय दर्शकों, सोमवार के दिन इस स्तोत्र का पाठ करने से सभी प्रकार के संकट दूर होते हैं, भगवान शिव जी की कृपा प्राप्त होती है। आप पाठ को अवश्य श्रवण करें और हमारे चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।